गं गणपतये नमः। श्रीमहागणपतिस्तोत्रम्। योगं योगविदां विधूतविविधव्यासङ्गशुद्धाशय प्रादुर्भूतसुधारसप्रसृमरध्यानास्पदाध्यासिनाम् आनन्दप्लवमानबोधमधुरामोदच्छटामेदुरम् तं भूमानमुपास्महे परिणतं दन्तावलास्यात्मना। तारश्रीपरशक्तिकामवसुधारूपानुगम्यं विदुः तस्मै स्तात्प्रणतिर्गणाधिपतये यो रागिणाभ्यर्थ्यते। आमन्त्र्य प्रथमं वरेति वरदेत्यार्तेन सर्वं जनं स्वामिन्मे वशमानयेति सततं स्वाहादिभिः पूजितः। कल्लोलाञ्चलचुम्बिताम्बुदतता विक्षुद्रवाम्भोनिधौ द्वीपे रत्नमये सुरद्रुमवनामोदैकमेधस्विनि मूले कल्पतरोर्महामणिमये पीठेक्षराम्भोरुहे षट्कोणाकलितत्रिकोणरचना सत्कर्णिके मुं भजे। चक्रप्रासरसालकार्मुकगदा सद्बीजपूरद्विजव्रीक्यग्रोत्पल पाशपङ्कजकरं शुण्डाग्रजाग्रद्घटम् आश्लिष्टं प्रियया सरोजकरया रत्नस्फुरद्भूषया माणिक्यप्रतिमं महागणपतिं विश्वेशमाशास्महे। दानाम्भः परिमेदुरप्रसृमरव्यालम्बिरोलम्बभृत् सिन्दूरारुणगण्डमण्डलयुगव्याजात् प्रशस्तिद्वयम् त्रैलोक्येष्टविधानवर्णसुभगं यः पद्मरागोपमं धत्ते सष्ट्रियमातनोतु सततं देवो गणानां पतिः। भ्राम्यन्मन्दरघूर्णना परवशक्षीराब्धिवीचिच्छटा सच्छायाश्चलचामरव्यतिकर श्रीगर्भसर्वङ्कषाः दिक्कान्ता घनसारचन्दनरसा साराश्रयन्तां मनः स्वच्छन्दप्रसरप्रलिप्तवियतो हेरम्बदन्तत्विषः। मुक्ताजालकरम्बितप्रविकसन्माणिक्यपुञ्जच्छटाकान्ताः कम्बुकदम्बचुम्बितवना भोगप्रवालोपमाः ज्योत्स्नापूरतरङ्गमन्थरतरत्सन्ध्यावयस्याश्चिरं हेरम्बस्य जयन्ति दन्तकिरणा कीर्णाः शरीरत्विषः। शुण्डाग्राकलितेन हेमकलशेनावर्जितेन क्षरन् नानारत्नचयेन साधकजनान् सम्भावयन् कोटिशः। दानामोदविनोदलुब्ध मधुपप्रोत्सारणाविर्भवत्कर्णान्दोलनकेलनो विजयते देवो गणग्रामणीः। हेरम्बं प्रणमामि यस्य पुरतः शाण्डिल्यमूले स्त्रिया बिभ्रत्याम्बुरुहे समं मधुरिपुस्ते शङ्खचक्रे वहन् न्यग्रोधस्य तले सहाद्रिसुतया शम्भुस्तथा दक्षिणे बिभ्राणः परशुं त्रिशूलमितया देव्या धरण्यासः। पश्चात्पिप्पलमाश्रितो रतिपतिर्देवस्य रत्योत्पले बिभ्रत्या सममैक्षवं धनुरिषून् पौष्पान् वहन् पञ्च च वामे चक्रगदाधरः स भगवान् क्रोडः प्रियङ्गोस्थले हस्त्योद्यच्छुकशालिमञ्जरिकया देव्या धरण्यासः। षट्कोणास्त्रिषु षट्सु षड्गजमुखाः पाशाङ्कुशाभीवरान् बिभ्राणाः प्रमदासखा पृथुमहाशोणाश्म पुञ्जत्विषः। आमोदः पुरतः प्रमोदसुमुखौ तञ्चाभितो दुर्मुखः
पश्चात्पार्श्वगतोऽस्य विघ्न इति यो विघ्नकर्तेति च आमोदादिगणेश्वरप्रियतमास्तत्रैव नित्यं स्थिताः कान्ताश्लेषरसज्ञमन्थरदृशः सिद्धिः समृद्धिस्ततः कान्तिर्या मदनावतीत्यपि तथा कल्पेषु या गीयते सान्यायापि मदद्रवा तदपरा द्राविण्यमुः पूजिताः आश्लिष्टौ वसुधेत्यथो वसुमती ताभ्यां सितालोहितौ वर्षन्तौ वसुपार्श्वयोर्विलसतस्तौ शङ्खपद्मौ निधि अङ्गान्यन्वथ मातरश्च परितः शक्रादयोब्जाश्रयाः तद्बाह्ये कुलिशादयः परिपतत्कालानलज्योतिषः इत्थं विष्णुशिवादितत्त्वतनवे श्रीवक्रतुण्डाय हुङ्काराक्षिप्त समस्तदैत्यपृतनां व्राताय दीप्तत्विषे आनन्दैकरसावबोधलहरी विध्वस्तसर्वोर्मये सर्वत्र प्रथमानमुग्धमहसे तस्मै परस्मै नमः सेवा हेवाकि देवासुरनरनिकरस्पारकोटीरकोटी कोटिव्याटीकमान द्युमणिसममणिश्रेणिभावेणिकानां राजन्नीराजनश्रीसकचरणनखद्योतविद्योतमानगः श्रेयः स्थेयः सदेयान् मम विमलदृशा बन्धुरं सिन्धुरास्यः एतेन प्रकटरहस्यमन्त्रमाला गर्भेण स्फुटतरसंविदास्तवेन यस्तौति प्रचुरतरं महागणेशं तस्येयं भवति वशं वदात्रिलोकी इति श्रीमत्परमहंसपरिव्राजकाचार्य श्रीराघवचैतन्यविरचितं महागणपतिस्तोत्रं सम्पूर्णम्।